ओम श्रीं ह्रीं श्रीं ग्लौगम कनापतये नमः वर वरद सर्व जनं मे वशमो नय स्वाहा ओम ऐं ह्रीं श्रीं श्री मातृने नमश्च विचकेय कृपिन्ये नमः नाम शिवोय ओम बम बम श्री गुरुभ्यो नमः मघिल चलल वेणु गोपाल दत्तात्रेय नमः ओम श्री लक्ष्मी मुहिमक स्वामिनी नमः श्रीं वसिम स्वमिनी नमः श्रीनृसिंहसंस्तुतिः भैरवाडम्बरं बाहुदं स्वायुधं चण्डकोपं महाज्वालमेकं प्रभुं शङ्कचक्राब्जगस्तं स्मरसुन्दरं च्युग्रमात्युष्टकतिम्बजेकं मुहुः वैरवाडम्बरं बाहुदं स्वायुधम् चण्डकोपं महाज्वालमेकं प्रभुं शङ्कचक्राब्जहस्तं स्मरत् सुन्दरं चुग्रमच्युष्णकतिम्बजेहन्मुभु दिव्यसिंहं महाबाहुशौर्यामृतं रक्तनेत्रं महादेवमाशाम्बरम् रौद्रमव्यक्तरूपं च दैत्याम्बरं वीरमादित्यभसं भजेहं मुहुः मन्दहसं महेन्द्र महेन्द्रेन्द्रमाधिस्तुतं हर्षदं शृवन्तं हार्षदं स्मश्रुवन्तं तिरज्ञप्तिकम् विश्वपालैर्विवन्द्यं वरेण्याग्रजं नाशिताशेषदुखं भजेहं मुहुः सव्यजूतं सुरेधिं वने चायिनं घोरमकप्रतापं महाभद्रकं दुर्निरीक्ष्यं सकस्रा तेजसा सञ्ज्वलन्तं भजेहं मुहुः सिंहवक्रं शरीरेण लोकाकृतिं वारणं पीडनानां समेषां गुरुं तारणं नराणां परं मुख्यमस्वप्नकानां भजेहं पावनं पुण्यमुतिं सुदेव्यं हरिम् सर्वविज्ञं भवन्तं महावज्रसं योगिनन्दं च धीरं परम विक्रमं देवदेवं रुजिंमं वजेहं ऊ सर्वमन्त्रैकरूपं सूदेचं शुभं सिद्धिदं जान्वतम सत्रिलोकेश्वरं वज्रहस्ते रुघं विश्वनिर्मापकं भीषणं भूमिपलं भजेहं मुहुः सर्वकरण्यकार्यमूर्तिं शरण्यं सुरं दिव्यतेजसमानप्रभं दैवतं तूलकायं महावीरमैश्वर्येदं भद्रमाद्यन्तवासं भजेहं मुहुः भक्तवात्सल्यपूर्णं च सङ्कर्षणं सर्वकामीश्वरं साधुचित्तस्थितं लोकपूज्यं स्थिरं चाच्युतं सोत्तमं मृत्युमृत्युं विशालं भजेहं मुहुः भक्तिपूर्णाङ्कृपाकारणां संस्तुतिं नित्यमेकैकवारं पठन् सज्जनः सर्वदाप्नोति सिद्धिं नृसिंहात्कृपां दीर्घमायुष्यमारोग्यमप्युत्तमम् इति श्रीनृसिंहसंस्तुतिः सङ्कोदम् ॐ नृसिंहाय नमः ॐ नृसिंहाय नमः ॐ नृसिंहाय नमः

केशवं च प्रपन्नोस्मि किं मे मृत्युः करिष्यति वासुदेवं जगज्योतिं भानुवन्नमतीन्द्रियं दामोदरं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति शङ्कचक्रधरं देवं शरणरूपिणमव्ययम् अधोक्षजं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति घं वामनं विष्णुं नरसिंहं जनार्दनं माधवं च प्रपन्नोऽस्मि किं मे मृत्यो करिष्यते पुरुषं पुष्करं पुण्यं क्षेमबीजं जगत्पतिं लोकनाथं प्रपन्नोऽस्मि किं मे मृत्यो करिष्यते भूतात्मानं महात्मानं जगजोनिमयोनिजम् वेष्य रूपं प्रपन्नोस्मै किम्मे मृत्यु करिष्यते सहस्र सेरसं देवं व्यक्ताव्यक्तं सनातनं महायोगं प्रपन्नोस्मै किम्मे मृत्यु करिष्यते हिच्छु दीर्घतमकन्ना स्तोत्रं तस्य महात्मनः अपयातस्ततो हितितेन जितो मृत्युर् मार्कण्डेयेन धीमता प्रसन्ने पुण्डरीकार्क्षे मृत्युं हि नासि दुर्लभं मृत्युञ्जयमिदं बोञ्ञा मृत्युप्रशमनं शुभं मार्कण्डेय हिताद्दाय स्वयं विष्णुर्वाचः यैतां बड़ते भत्यादिकालं नेतस्पुतिः माकाले तस्य मृत्युं मृत्युस्यान्नरस्याच्युतसे चेतसः हृत्पद्ममध्ये पुरुषं पुराणं नारायणं शाश्वतमादिदेवं कञ्चिञ्च सूर्यादपि राजमानं मृत्युं सयोगे जितवां सदैव इति श्रीनरसिंहपुराणे सप्तमोऽध्याये मार्कण्डेय प्रोक्त सम्पूर्णम् नर सिंहाय ओम ओ नारिंहाय नम लोका समस्ता सुखिनो लोका समस्ता भवन्तु लोका समस्ता सुखिनो ओम शां शाते शाँद स्वस्थ